श्रीमद्विष्णुमङ्घ्रिनिष्ठातिगुणगुरुतमः श्रीमदानन्दतीर्थ त्रैलोक्याचार्यपादोज्ज्वलजलजलसत्पांसवोऽस्मान् पुनन्तु वाचां यत्र प्रणेत्री त्रिभुवनमहिता शारदा शारदेन्दु ज्योत्स्ना भद्रस्मितश्रीधवलितककुभा प्रेमभारं बभार उत्कण्ठा कुण्ठकोलाहलजवविदिता जस्रसेवानुवृद्ध प्राज्ञात्मज्ञानधूतान्धतमससुमनो मौलिरत्नावलीनाम् भक्त्युद्रेकावगाढप्रघटनसघटात्कारसङ्घृष्यमाण प्रान्तप्राग्र्याङ्घ्रिपीठोत्थितकनकरजः पिञ्जरारञ्जिताशाः जन्माधिव्याध्युपाधिप्रतिहतिविरहप्रापकाणां गुणानाम् अग्र्याणामर्पकाणां चिरमुदितचिदानन्दसन्दोहदानाम् एतेषामेष दोषप्रमुषितमनसां द्वेषिणां दूषकाणां दैत्यानामार्तिमन्धे तमसि विदधतां संस्तवेनास्मि शक्तः अस्याविष्कर्तुकामं कलिमलकलुषेऽस्मिन् जने ज्ञानमार्गम् वन्द्यं चन्द्रेन्द्ररुद्रद्युमणिफणिवयो नायकाद्यैरिहाद्य मध्वाख्यं मन्त्रसिद्धं किमुत कृतवतो मारुतस्यावतारम् पातारं पारमेष्ठ्यं पदमपविपदः प्राप्तुरापन्नपुंसाम् उद्यद्